श्री श्री कृष्ण चैतन्य महाप्रभु प्रिय पार्षद श्रील प्रबोधानंद सरस्वती गोस्वामी विरचित श्री राधा रस सुधा निधि। निंदन्तं पुलकोत्करेण विकषन्निपप्रसूनच्छविं प्रोर्ध्वीकृत्य भुजद्वयं हरिहरि त्युच्चैर्वदन्तं मुहुः नृत्यन्तं द्रुतमश्रुनिर्झरचयैः सिञ्चन्तमुर्वीतलं गायन्तं निजपार्षदैः परिवृतं श्रीगौरचन्द्रं नुमः। यस्या कदापि वसनाञ्चलखेलनोत्थ धन्यातिधन्यपवनेन कृतार्थमानि योगीन्द्रदुर्गमगतिर्मधुसूदनोऽपि तस्या नमोऽस्तु वृषभानुभुवो दिशेऽपि। ब्रह्मेश्वरादिसुदुरूहपदारविन्द श्रीमत्परागपरमाद्भुतवैभवाया सर्वार्थसाररसवर्षिकृपार्द्रदृष्टे तस्याः नमोऽस्तु वृषभानुभुवो महिम्ने। यो ब्रह्मरुद्रशुकनारदभीष्ममुख्यै रालक्षितो न सहसा पुरुषस्य तस्य सद्यो वशीकरणचूर्णमनोन्तशक्तिं तं राधिकाचरणरेणुमनुस्मरामि। आधाय मूर्धनि यदा पुरुदारगोप्यः काम्यं पदं प्रियगुणैरपि पिच्छमौलेः भावोत्सवेन भजतां रसकामधेनुं तं राधिकाचरणरेणुमहं स्मरामि। दिव्यप्रमोदरससार निजाङ्गसंग पीयूषवीचिनिचयैरभिषेचयन्ति कन्दर्पकोटिशरमूर्च्छितनन्दसूनो संजीवनी जयति कापि निकुञ्जदेवी। तन्नः प्रतिक्षणचमत्कृतचारुलीला लावण्यमोहनमहामधुराङ्गभङ्गी राधाननं हि मधुराङ्गकलानिधान माविर्भविष्यति कदा रससिन्धुसारम्। यत्किङ्करीषु बहुशः खलु काकुवाणी नित्यं परस्य पुरुषस्य शिखण्डमौलेः
तस्याः कदा रसनिधेर्वृषभानुजाया स्तत्केलिकुञ्जभवनाङ्गनमार्जनीष्याम्। वृन्दानि सर्वमहता मपहाय दूरात् वृन्दाटवीमनुसरप्रणयेन चेतः सत्तारणीकृतशुभावसुधारसौघम् राधाभिधानमिह देव्यनिधानमस्ति। केनापि नागरवरेण पदे निपत्य सम्प्रार्थितैकपरिरम्बरसोत्सवायाः सभ्रूविभङ्गमतिरङ्गनिधेः कदा ते श्रीराधिके नहि नहीति गिरः शृणोमि। यत्पादपद्मनखचन्द्रमणिच्छटाया विस्फूर्जितं किमपि गोपवधूष्वदर्शे पूर्णानुरागरससागरसारमूर्तिः साराधिका मयि कदापि कृपां करोतु। उज्जृम्भमाणरसवारिनिधेस्तरङ्गैः रङ्गैरिव प्रणयलोलविलोचनायाः तस्याः कदानुभविता मयि पुण्यदृष्टिर्वृन्दाटवी नवनिकुञ्जगृहाधिदेव्याः। वृन्दावनेश्वरि तवैव पदारविन्दम् प्रेमामृतैकमकरन्दरसौघपूर्णम् हृद्यर्पितं मधुपतेः स्मरतापमुग्रम् निर्वापयत् परमसेतलमाश्रयामि। राधाकरावचितपल्लववल्लरीके राधापदाङ्कविलसन् मधुरस्थलीके राधायशोमुखरमत्तखगावलीके राधाविहारविपिने रमतां मनो मे। कृष्णामृतञ्चलविगाढुमितीरिताहं तावत्सहस्वरजनी सखिया वदेति इत्थं विहस्य वृषभानुसुते हलप्स्ये मानं कदा रसदकेलिकदम्बजातम्। पादाङ्गुले निहितदृष्टिमपत्रपिष्णुम् दूरादुदीक्ष्य रसिकेन्द्रमुखेन्दुबिम्बम् वीक्षे चलत्पदगतिं चरिताभिरामां झङ्कारनूपुरवतीं बत कर्हि राधाम्।
उज्जागरं रसिकनागरसङ्गरङ्गैः कुञ्जोदरे कृतवती नुमुदारजन्याम् सुस्नापिता हि मधुनैव सुभोजिता त्वं राधे कदा स्वपिषि मत्करलालिताङ्घ्रिः। वैदग्ध्यसिन्धुरनुरागरसैकसिन्धुर्वात्सल्यसिन्धुरतिसान्द्रकृपैकसिन्धुः लावण्यसिन्धुरमृतच्छविरूपसिन्धुः श्रीराधिका स्फुरतु मे हृदि केलिसिन्धुः। दृष्ट्वैव चम्पकलतेव चमत्कृताङ्गी वेणुध्वनिं क्वच निशम्य च विह्वलाङ्गी सा श्यामसुन्दरगुणैरनुगीयमानैः प्रीता परिष्वजतु मां वृषभानुपुत्री। श्रीराधिके सुरतरङ्गिनि तम्बभागे काञ्ची कलापकलहंसकलानुलापैः मञ्जीरसंयुतमधोव्रतगुञ्जिताङ्घ्रि पङ्केरुहैः शिशिरयस्वरसच्छटाभिः। श्रीराधिके सुरतरङ्गिणि दिव्यकेली कल्लोलमालिनि लसद्वदनारविन्दे श्यामामृताम्बुनिधि सङ्गमतीव्रवेगी न्यावर्तनाभिरुचिरे मम सन्निधेहि। सत्प्रेम सिन्धुमकरन्दरसौघधारा सारानजस्रमभितः स्रवदाश्रितेषु श्रीराधिके तव कदा चरणारविन्दं गोविन्दजीवनधनं शिरसा वहामि। संकेत कुंज मनुकुंजरमन्दगामी न्यादाय दिव्यमृदुचन्दनगन्धमाल्यं त्वां कामकेलिरभसे न कदाचलन्तीं राधे नु यामि पदवी मुपदर्शयन्ति। गत्वा कलिन्दतनया विजनावतार मुद्वर्तयन्त्यमृतमङ्गमनङ्गजीवं श्रीराधिके तव कदा नवनागरेन्द्रं पश्यामि मग्ननयनं स्थितमुच्चनीपे। सत्प्रेमराशि सरसो विकसत्सरोजं स्वानन्द
सीधुरससिन्धुविवर्धनेन्दुं तच्छ्रीमुखं कुटिलकुन्तलभृङ्गजुष्टं श्रीराधिके तव कदा नु विलोकयिष्ये। लावण्यसार रससार सुखैकसारे कारुण्यसार मधुरच्छविरूपसारे वैदग्ध्यसार रतिकेलिविलास सारे राधाभिधे मम मनो खिलसार सारे। चिंतामणि प्रणमतां व्रजनागरीणां चूडामणि कुलमणिर्वृषभानुनाम्नः सा श्यामकामवरशान्तिमणिर्निकुञ्ज भूषामणिर्हृदयसम्पुटसन्मणिर्नः मञ्जुस्वभाव मधिकल्पलतानिकुञ्जम् व्यञ्जन्तमद्भुतकृपा रसपुञ्जमेव प्रेमामृताम्बुधिमगाधमबाधमेतं राधाभिधं द्रुतमुपाश्रयसाधुचेतः। श्रीराधिकां निजविटेन सहालपन्तीं शोणाधरप्रसृमरच्छविमञ्जरीकां सिन्दूरसंवलित मौक्तिकपङ्क्तिशोभां यो भावयेद्दशनुकुन्दवतीं स धन्यः। पीतारुणच्छविमनन्ततडिल्लताभां प्रौढानुराग मदविह्वलचारुमूर्तिं प्रेमास्पदां व्रजमहीपतितन्महिष्योर्गोविन्दवन्मनसि तां निदधामि राधाम्। निर्माय चारुमुकुटं नवचन्द्रकेण गुञ्जाभिरारचितहारमुपाहरन्ति वृन्दाटवी नवनिकुञ्जगृहादिदेव्या श्रीराधिके तव कदा भवितास्मि दासी। संकेत कुञ्जमनुपल्लवमास्तरितुं तत्तत्प्रसादमभितः खलु संवरीतुं त्वां श्यामचन्द्रमभिसारयितुं धृताशे श्रीराधिके मयि विधेहि कृपा कटाक्षम्। दूरादपास्य स्वजनान् सुखमर्थकोटिं सर्वेषु
साधनवरे सुचिरं निराशः वर्षन्तमेव सहजाद्भुतसौख्यधाराम् श्रीराधिका चरणरेणुमहं स्मरामि। बृन्दाटवी प्रकट मन्मथकोटिमूर्तेः कस्यापि गोकुलकिशोरनिशाकरस्य सर्वस्वसम्पुटमिव स्तनशातकुम्भ कुम्भद्वयं स्मरमनो वृषभानुपुत्र्याः सान्द्रानुराग रससारसरः सरोजं किं वा द्विधा मुखचौन्द्रभासा तन्नूतनस्तनयुगं वृषभानुजाया स्वानौदसीधु मकरन्दघनं स्मरामि। क्रीडासरः कनकपङ्कजकुट्मलाय स्वानन्दपूर्ण रसकल्पतरोः फलाय तस्मै नमो भुवनमोहनमोहनाय श्रीराधिके तव नव स्तनमण्डला पत्रावलीं रचयितुं कुचयो कपोले बद्धुं विचित्रकबरीं नवमल्लिकाभिः अङ्गं च भूषयितुमा भरणैर्धृताशे श्रीराधिके मयि विधेहि कृपावलोकम् श्यामेति सुन्दरवरेति मनोहरेति कन्दर्पकोटिललितेति सुनागरेति सोत्कण्ठमन्निगृह्णति मुहुराकुलाक्षी सा राधिका मयि कदानुभवेत् प्रसन्ना। वेणुः करान्निपतितः स्खलितं शिखण्डं भ्रष्टं च पीतवसनं व्रजराजसूनोः यस्याः कटाक्षशरघातविमूर्छितस्य तां राधिकां परिचरामि कदा रसेन। तस्या अपार रससारविलासमूर्ते रानन्दकन्द परमाद्भुत सौम्यलक्ष्म्याः ब्रह्मादिदुर्गमगतेर्वृषभानुजाया कैङ्कर्यमेव मम जन्मनि जन्मनि स्यात्। पूर्णानुराग रसमूर्तितडिल्लताभं
ज्योतिः परं भगवतो रतिमद्रहस्यम् यत्प्रादुरस्ति कृपया वृषभानुगेहे स्यात् किङ्करी भवितुमेव ममाभिलाषः। प्रेमोल्लसद्रसविलासविकासकौन्दम् गोविन्दलोचनवितृप्तचकोरपेयम् सिञ्चन्तमद्भुतरसामृतचन्द्रिकौघैः श्रीराधिका वदनचन्द्रमहं स्मरामि। सङ्केतकुञ्जनिलये मृदुपल्लवेन क्लृप्ते कदापि नवसङ्गभयत्रपाढ्याम् अत्याग्रहेण करवारिरुहे गृहीत्वा नेष्ये विटेन्द्रशयने वृषभानुपुत्री सद्गन्धमाल्य नवचन्द्रलवङ्गसङ्ग ताम्बूलसम्पुटमधेश्वरि मां वहन्तीं श्यामन्तमुन्मदरसादभिसंसरन्ती श्रीराधिके करुणया नुचरीं विधेहि। श्रीराधिके तव नवोद्गमचारुवृत्त वक्षोजमेव मुकुलद्वयलोभनीयम् श्रोणीन्दधद्रसगुणैरुपचीयमानम् कैशोरकं जयति मोहनचित्तचोरम् संलापमुच्छलदनङ्गतरङ्गमाला संक्षोभितेन वपुषा व्रजनागरेण प्रत्यक्षरं शरदपाररसामृताब्धिं श्रीराधिके तव कदानुशृणोम्यदूरात् अङ्कस्थितेऽपि दयिते किमपि प्रलापं हा मोहनेति मधुरं विदधत्यकस्मात् श्यामानुरागमदविह्वलमोहनाङ्गी श्यामामणिर्जयति कापि निकुञ्जसीम्नि कुञ्जान्तरे किमपि जातरसोत्सवायाः श्रुत्वा तदालपित शिञ्जितमिश्रितानि श्रीराधिके तव रः परिचारिकाहं द्वारस्थिता रसहृदे पतिता कदा स्याम् वीणाङ्करे मधुमतीं मधुरस्वरां ता माधाय नागरशिरोमणिभावलीलां गायन्त्यहो दिनमपारमिवाश्रुवर्षैः
दुःखान्नयन्त्यहसा हृदि मे स्तुराधा अन्योन्यहास परिहास विलास केली वैचित्र्यजृम्भितमः रसवैभवेन वृन्दावने विलसता परितं विदग्ध द्वन्द्वेन केनचिदहो हृदयं मदीय।